अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे तावत् आदौ प्रमुखाः वार्ताः। गृहमन्त्री अमित शाहः अद्य असमराज्ये लचित बरफूकन रक्षा अकादम्याः उद्घाटनं कुर्यात्। मिजोरम राज्ये अपि असम राइफल्स् इत्येतस्य कार्यक्रमविशेषे अपि कुर्यादसौ सहभागम्। भारतेन कश्मीर विषये संयुक्त राष्ट्रमञ्चे पाकिस्तानं सभर्त्सनम् उक्तम्। प्रतिवेशि देशस्य दुराग्रहाश्रिता मानसिकता सर्वैः ज्ञायते। जम्मू कश्मीर क्षेत्रं तावत् भारतस्य अभिन्नाङ्गम्। रशिया यूक्रेन युद्धविराम विषये पुतिन इत्येतेन सह संवादं विधाय ट्रम्प इत्येतेन उक्तम्। आवयोः चर्चा सम्यग् रूपेण जाता। युद्धस्य शीघ्रमेव भवेत् समापनम् इत्याशाम् अपि असौ प्रकटितवान्। मार्क कार्नी इत्यसौ केनडा देशस्य सशपथं नूतनः प्रधानमन्त्री जातः। उक्तवान् असौ केनडा देशः न कदापि संयुक्तराज्य अमेरिका देशस्य भागः भविष्यति इति। क्रीडावार्तासु अद्य महिलावर्गीयायाः IPL इत्येतस्याः प्रतियोगितायाः निर्णायिका स्पर्धा विजेतृत्वम् अर्जितुं डेल्ही कैपिटल्स् मुम्बै इंडियन्स् इत्येते दले परस्परं क्रीडेत अद्य। साम्प्रतं वार्ताः विस्तृतीकृताः। गृहमन्त्री अमित शाहः अद्य असमराज्ये अनेक विकासयोजनानां शुभारम्भं कुर्यात्। असौ अत्याधुनिक लचित बरफूकन रक्षा अकादम्याः उद्घाटनमपि कुर्यात्। आरक्षा अकादम्याः आवासीय परियोजनायाः आधारशिलामपि असौ सहैव तत्र स्थापयेत्। एतस्मिन् अवसरे असमराज्यस्य मुख्यमन्त्रिणं हिमन्त बिस्वा शर्मा इत्येतम् अथ केन्द्रीयमन्त्रिणं सर्बानन्द सोनोवालं समेत्य अनेके मन्त्रिणः उपस्थिताः भवेयुः। अमित शाहः ह्यः सायम् असमराज्यस्य गोलाघाटस्थलं प्राप्तवान्। तावत् गृहमन्त्री अद्य द्विप्रहरे मिजोरम राज्यमपि गच्छेत्, यत्र असौ असम राइफल्स् इत्येतस्य आश्रयस्थलभूतः कार्यालयः आयजोल् इत्यतः जोखा वसाङ्ग क्षेत्रे स्थानान्तरितः भवेत्। इत्येतदालक्ष्य आयोजिते कार्यक्रमे अपि सम्मिलितः भवेत्। भारतेन कश्मीर विषये संयुक्त राष्ट्रमञ्चे पाकिस्तानं पुनरपि सभर्त्सनम् उक्तं यत् प्रतिवेशि देशस्य दुराग्रहाश्रिता मानसिकता जगति सर्वैः पूर्वतः ज्ञायते एव इति। इस्लामातङ्कवाद विरुद्ध संघर्षमालक्ष्य संयुक्त राष्ट्रगत समुपवेशने भारतस्य स्थायी प्रतिनिधिः पर्वतनेनी हरीशः एवं सबलम् उक्तवान्। तेन पुनरपि दृढतया उक्तं यत् जम्मू कश्मीर क्षेत्रं भारतस्य अभिन्नम् अङ्गमस्ति, सदैव स्थास्यति च इति। इतः पूर्वं भारतेन पाकिस्तानगत रेलयानबद्धीकरण प्रकरणम् अभिलक्ष्य पाकिस्तानारोपः सर्वथा निराकृतः। जनसञ्चारमाध्यमिकानां प्रश्नान् आलक्ष्य पाकिस्तानपक्षतः आधिकारिकटिप्पण्याः प्रत्युत्तरे विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः सबलं निरूपितवान् यत् पाकिस्तानेन निराधारारोपाः विहिताः सन्ति। सम्पूर्णं विश्वं हि जानाति यत् वैश्विकातङ्कवादस्य केन्द्रं किमस्ति इति। वस्तुतः पाकिस्तानं स्वान्तर्वर्तिनीः समस्याः पश्येत् अथ तदनु स्ववैफल्यार्थम् अन्यं कमपि आक्षेपेत् इति। ऐषमः मे मासस्य प्रथमदिनाङ्कात् वेव्स् इत्याख्यशिखरसम्मेलनसमायोजनार्थं केन्द्रप्रशासनं सर्वतः सज्जतां सम्पादयति। एतस्मात् शिखरसम्मेलनसमायोजनक्रमात् पूर्वं जनसञ्चारमनोरञ्जनक्षेत्रयोः राष्ट्रान्तरीयसहयोगसंवर्धनदिशायां महत्त्वपूर्णपदक्षेपानुगुणं नवदिल्लीस्थिते सुषमास्वराजभवने विशेषसत्रमनुष्ठितम् अजायत। एतदवसरे विदेशमन्त्री डॉक्टर एस जयशंकरः निरूपितवान् यत् जनसञ्चार-मनोरञ्जनक्षेत्रयोः प्रविधीनाम् उपयोगः अतिमात्रं जायमानः अस्ति। तेन अत्रैव उक्तं यत् भारते कथावाचनस्य परम्परा अत्यन्तं प्राचीना अस्ति इति। साम्प्रतं प्रविधिबलसाहाय्येन समं विषयसर्जकाः कला संस्कृतिजातं तावत् इतोपि अग्रे समुन्नतरीत्या नेतुमर्हन्ति इति सर्वैः ज्ञेयम्।
वेव्स इत्याख्यशिखरसम्मेलनं समाश्रित्य एतस्य मुख्यकार्यपालकाधिकारिणा अचल मल्होत्रा इत्येतेन जनसञ्चारमनोरञ्जनविश्वार्थं सम्मेलनमेतत् महनीयमञ्चत्वेन निरूपितम्। तेन कथितं यत् सम्मेलनं हि एतत् विभिन्नक्षेत्रीयविशेषज्ञान् अथ वैश्विकनेतॄन् च युगपदेकस्मिन्नेव मञ्चे आनीयात् यत्र अध्यन्तर्जालफलके दृश्यश्रव्यसामग्र्यादिषु क्रीडादिषु च नवप्रविधीनां प्रभावमाश्रित्य विशेषतः चर्चा भविष्यति इति। वेव्स एक कन्वर्जेंस इवेंट है जो मीडिया और एंटरटेनमेंट के सारे पहलुओं को एक साथ जोड़ेगा। इसमें मीडिया और एंटरटेनमेंट के ऊपर टेक्नोलॉजी का जो इम्पैक्ट है उसको मायने रखते हुए वेव्स के कंपोनेंट्स जैसे कि गेमिंग, ऑडियो विजुअल सेक्टर में AVGC सेक्टर हुआ और OTT चैनल्स हुए, सबको एकत्रित करके एक कन्वर्जेंस समिट विश्व भर से इन सब के मुख्य संचालकों को बुलाया जाएगा और एक चर्चा का विषय इस समिट के द्वारा उभरेगा। एतेन सहैव वेव्स इत्याख्यशिखरसम्मेलनस्य मुख्यकार्यपालकाधिकारी उक्तवान् यत् शिखरसम्मेलनस्य एतस्य परिकल्पनां प्रधानमन्त्री नरेन्द्र मोदी 19-20सहस्रतमे एव वर्षे विहितवान् अथ अत्र विभिन्नस्तरेषु अनेकप्रमुखघटकानां सन्निवेशनमपि विहितमस्ति इति। तमिलनाडु प्रशासनेन एतद्वित्तवर्षार्थं भारतीयरूप्यकस्य देवनागरीलिपियुतस्य अर्थसङ्कल्पगतप्रतीकचिह्नस्य स्थाने तमिलाक्षरस्य उपयोगः विहितः अस्ति। एतदेवालक्ष्य वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या एक्स इत्याख्ये सामाजिकान्तर्जालफलके विलिखितवती यत् रूप्यकप्रतीकचिह्नं राष्ट्रीयराष्ट्रान्तरीयस्तरयोः विशेषतः अभिज्ञायते अथ वैश्विकस्तरीयवित्तीयव्यवहारे अपि भारतस्य अभिज्ञापकत्वेन प्रसिद्धमेतत् इति। अथ यदा भारतं UPI इत्येतस्य उपयोगं विधाय देशान्तरेषु अपि वित्तीयव्यवहारं साधयति तदा स्वराष्ट्रीयमुद्राप्रतीकचिह्नं प्रति एवम् अवमाननमपि उचितम् इति। सीतारामन्वर्यया अग्रे लिखितं यत् वस्तुतः इण्डोनेशिया, मालदीव, मॉरिशस, नेपाल, सेशल्स, श्रीलङ्कादिदेशेषु आधिकारिकरूपेण रूप्यकस्य किं वा रूप्यकेण सम्मिश्रितस्यैव नाम्नः स्वस्वमुद्राख्यार्थम् उपयोगः जायते। सा इतोपि विशदय्य तत्र विलिखितवती यत् सर्वे अपि निर्वाचिताः प्रतिनिधयः अधिकारिणः च संविधानमनुसृत्य स्वराष्ट्रस्य सम्प्रभुतायाः अखण्डतायाः च संरक्षणाय शपथवचनं गृह्णन्ति। अतः राज्यस्य अर्थसङ्कल्पगतरूप्यकचिह्नरूपस्य प्रतीकचिह्नस्य अपसारणं सर्वथा शपथवचनविरुद्धमेव। तया इतोपि सभर्त्सनं विलिखितं यद् विडम्बनाविषयः एव एषः यत् रूप्यकचिह्नमेतत् द्रमुक् इत्येतद्दलीय पूर्वविधायकस्य M धर्मलिङ्गम् इत्येतस्य पुत्रः D उदयकुमार इत्यसौ आरेखितवान्। परम् अधुना द्रमुक् इत्येतदेव दलम् एतदपसार्य राष्ट्रीयप्रतीकचिह्नमेव न न्यक्करोति। प्रत्युत तमिलयुवकस्य रचनात्मकं योगदानमपि साकल्येन अवहेलयति इति। ध्यातव्यमेतत् यत् रूप्यकशब्दः सर्वथा संस्कृतेन सम्बद्धः अथ रूपाई इत्येषः तमिलशब्दः अपि संस्कृतशब्देन एव संयुतः इति। वस्तुतः तमिलनाडु श्रीलङ्कागतवाणिज्यक्रमे अपि शताब्दीभ्यः शब्दस्य एतस्य एव व्यवहरणं जायते इत्यपि अवधातव्यम्। तमिलनाडु राज्य प्रशासन पक्षतः स्वीयार्थसङ्कल्पे रूप्यकप्रतीकचिह्नस्य स्थाने तमिलाक्षरस्य उपयोगसम्बद्धे विवादावधौ देवनागरीलिपियुतस्य रूप्यकस्य आरेखकः IIT गुवाहाटी इत्यत्र च आचार्यः प्रोफेसर उदयकुमार धर्मलिङ्गम् इत्यसौ स्ववक्तव्यं प्रकाशितवान्। तेन उक्तं यद् बहुवर्षानन्तरं विवादस्य अपेक्षा न कथमपि आसीत् इति। रशिया देशस्य राष्ट्रपति व्लादिमिर पुतिन इत्यसौ यूक्रेन देशमालक्ष्य 30 दिनावधिकसङ्घर्षविरामसम्बद्धं संयुक्तराज्यामेरिकीयप्रस्तावं सैद्धान्तिकरूपेण अनुमतवान्। परमेतस्मिन् विषये ससमयं विचारावश्यकता इत्यपि असौ प्रतिपादितवान्। तेन उक्तं यत् एतेनैव अन्ततः शान्तिः स्थैर्यं च जायेत यद्द्वारा सङ्कटस्य मूलकारणानाम् अभिज्ञानं भवेत्। पुतिन इत्यसौ मास्को नगरे पत्रकारसम्मेलने उक्तवान् यत् एतेन सङ्घर्षविरामेण स्थायिनी शान्तिः आगच्छेत्। एतस्मिन्नेव क्रमे व्लादिमिर पुतिन इत्यसौ संयुक्तराज्यामेरिका देशस्य राष्ट्रपतये डोनाल्ड ट्रम्प इत्येतस्मै धन्यवादमपि ज्ञापितवान्। सहैव तेन चीन, भारत, ब्राजील, दक्षिण अफ्रीका देशानां नेतृभ्यः अपि
धन्यवाद वचांसि व्याहृतानि। यूक्रेन देशस्य राष्ट्रपतिः वोलोदिमिर् जेलेन्स्की इत्यसौ उक्तवान् यत् रशिया देशस्य व्लादिमिर् पुतिन् इत्यसौ युद्धविरामप्रस्तावं स्वीकर्तुं न सज्जः अस्ति, परन्तु संयुक्तराज्य अमेरिकीयं राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं प्रत्यक्षतः एतत् वक्तुं कथञ्चित् आक्रान्तः इति मे प्रतिभाति असौ। जेलेन्स्की इत्यसौ स्वसम्बोधनक्रमे निरूपितवान् यत् रशिया देशः युद्धविरामः सविलम्बं भवतु उताहो सर्वथैव युद्धविरामः न भवतु एतदर्थमेव समयान् निर्धारयति। रशिया देशस्य राष्ट्रपतिः व्लादिमिर् पुतिन् इत्यसौ सुरक्षा परिषदः स्थायी सदस्यानाम् उपवेशने उक्तवान् यत् संयुक्तराज्यामेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य कुर्स्क इति क्षेत्रे यूक्रेन सैनिकान् न मारयतु इत्येतस्य आह्वानस्य परिपालनाय कीव शासनं पूर्वं स्वसैनिकेभ्यः आत्मसमर्पणपरम् आदेशं प्रदद्यात् इति। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ स्वीयादेशविरुद्धं तत्रत्य न्यायालयस्य विनिर्देशेन आबद्धः अस्ति। वस्तुतः कैलिफोर्नियास्थ न्यायालयः संयुक्तराज्य अमेरिकीयान् 6 संख्याकान् मन्त्रालयान् आदिशत् यत् ते अचिरादेव बहिष्कृतानां सहस्राधिककर्मचारिणां पुनरपि नियुक्तिं कुर्युः इति। सैन् फ्रान्सिस्को इत्यत्र वादश्रवणक्रमे जनपदन्यायाधीशः विलियम एल्स् इत्यसौ संयुक्तराज्य अमेरिकीयान् रक्षा कृष्योर्जा वित्तादि मन्त्रालयान् एवम् आदिष्टवान्। असौ उक्तवान् यत् कर्मचारी प्रबन्धन कार्यालयस्य पार्श्वे वृत्तेः निष्कासनस्य बहिष्करणस्य वा आदेशशक्तिः नास्ति इति। ग्रीनलैंड द्वीपे संयुक्तराज्य अमेरिकीयम् आधिपत्यं स्यात् तदर्थं नीतिनिर्धारणक्रमे संयुक्तराज्य अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य महत्त्वपूर्णं वक्तव्यं समक्षमायातमस्ति। वस्तुतः असौ सविश्वासमुक्तवान् यत् संयुक्तराज्य अमेरिका देशः ग्रीनलैंड द्वीपे स्वनियन्त्रणं विधातुमर्हति इति। तेन इतोपि उक्तं यत् नाटो इत्येतस्य महासचिवः मार्क रट् इत्यसौ एतस्मिन् विषये महत्त्वपूर्णां भूमिकां निभालयितुं शक्नोति इति। मार्क कार्नी इत्यसौ कैनेडा देशस्य सशपथं नूतनः प्रधानमन्त्री जातः। 59 वर्षदेशीयः कार्नी इत्यसौ प्रधानमन्त्रिणः जस्टिन् ट्रूडो इत्येतस्य स्थानं गृहीतवान्, येन जनवरी मासे एव स्वपदात् त्यागपत्रं प्रदत्तमासीत्। मार्क कार्नी वस्तुतः वित्तीयजगते विश्वसनीयनेतृरूपेण ज्ञायते। तावत् तेन पदगतशपथग्रहणात् परमुक्तं यत् कैनेडा देशः न कदापि संयुक्तराज्य अमेरिका देशस्य भागः भविष्यति इति। अद्य महिलावर्गीयायाः IPL इत्येतस्याः प्रतियोगितायाः निर्णायिका स्पर्धा जायेत, यत्र विजेतृत्वम् अर्जितुं डेल्ही कैपिटल्स मुम्बै इंडियन्स इत्येते दले परस्परं क्रीडेत्। मुम्बै महानगरे ब्रेबोर्न क्रीडाङ्गणे डेल्ही कैपिटल्स इति दलं प्रथमतः प्रतियोगितामेतां जेतुं प्रयतेत। अपरत्र मुम्बै इंडियन्स इति दलं द्वितीयवारम् एतां प्रतियोगितां जेतुं श्रेष्ठप्रदर्शनाय उद्यतं भवेत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। कश्मीर से कन्या